മംഗളമംഗലേ ശി സർവാത്ഥസാധി കെ ശരണ്േ ത്രയംബകൗരി നാരായണി നമോസ്തു തേസുസ വന്തിസുന്ദരി മാധവി चन्द्रिसहोदरि हे ममयि मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुळभाषिणि वेदनुदे पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुदे जय जय हे मधुसूदनकामिनि आदिलक्ष्मी सदा पालय माम् ഷ നാശിനി കാമിനി വൈദിക വൈദികരൂപിണി വേദമയേ ക്ഷീരസമോദ്ഭവമംഗളരൂപിണി മന്ത്രനിവാസിനി മന്ത്രനുദേ मङ्गलदायिनि अम्बुजवासिनि देवगणाशिदपादयुधे जय जय हे मधुसूदनकामिनि धान्यलक्ष्मी सदा पालय मां सदा पालय माम् जयवरवर्षिणि वैष्णविभार्गवि मन्त्रस्वरूपिणि मन्द्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचिनि साधुजनाशिदपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मी सदा पालय मां धैर्यलक्ष्मी सदा पालय मां जय जय दुर्गेदिनाशिनि कामिनि सर्वफलप्रदशास्त्रमहे रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुदे हरिहरब्रह्मसुपूजितसेवित स्तापनिवारिणि पादयुधे जय जय हे मधुसूदनकामिनि गजलक्ष्मीरूपेण पालय मां गजलक्ष्मीरूपेण पालय माम् अयिखगवाहिनि मोहिनि च कृणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहिदैषिणि सप्तस्वरभूषितगाननुदे सकलसुरासुर देवमुनीश्वर मानवन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मी सदा पालय मां सन्तानलक्ष्मी सदा पालय मां जय कमलासिनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चिदकुङ्कुमधूसर भूषितवासिदवद्यनुदे कनकधरास्तुति वैभववन्दितशङ्करदेशिगमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मी सदा पालय मां विजयलक्ष्मी सदा पालय माम् प्रणतसुरेश्वरि भारधि भार्गवि रत्नमये मणिमयभूषित कर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामिदफलप्रदहस्तयुदे जय जय हे मधुसूदनकामिनि विद्यालक्ष्मी सदा पालय मां विद्यालक्ष्मी सदा पालय माम् धिमि धीमिं धिमिं दिमि धिं धिमि दुन्धुपिनादसुपूर्णमये घुमघुमघुमघुम घुं गुम गुं गुम शङ्खनिनादसुवाद्यनुदे वेदपुराणेतिहासुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय मां धनलक्ष्मीरूपेण पालय मां धनलक्ष्मीरूपेण पालय माम्